நவராத்திரி 9 நாள் பாராயணம். முதல் நாள் பாராயணம். தேவி மாஹாத்மியம் அத பிரதமச்சரித்திரம். ஓம் அஸ்ய பிரதமச்சரித்திரஸ்ய பிரம்மா ருஷிः गायत्रीच्छन्दः महाकाली देवता नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकालीप्रीत्यर्थे जपे विनियोगः. महाकाली ध्यानं खड्गं चक्रगतेषु चापपरिगान् शूलं पुशुण्डीं शिरः शङ्खं सन्तदतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां यां हन्तुं मधुकैटभौ जलजभूस्तुष्टावसुब्धे हरौ नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां. प्रथमोऽध्यायः मधुकैटभवधः. ओं नमश्चण्डिकायै. ॐ ऐं मार्कण्डेय उवाच. सावर्णिसूर्यधनयो यो मनुगद्यतेष्टमः निशामय ततुद्बत्तिं विस्तराद्गततो मम महामायानुभावेन यथा मन्वन्तरादिवः स बभूव महाभागसावर्णिधनयो रवे स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवः सुरदो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि वौरसान् बभूवुश्चत्रवो भूपाः कोला विद्वंसिनस्तदा तस्य धैर्यभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सधैर्युद्धे कोला विद्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशातिभोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः घोषो बलं चापहृतं तत्रापि स्वपुरे ततः तदो मृगया व्याजेन हृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगगनं वनं तस दद्दाश्रममद्राक्षि द्विजवर्यस्य मेधसः प्रशान्तस्वापताकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चित् सकालञ्च मुनिना तेन सत्कृतः इदच्चेदच्च विचरंस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वा कृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसवृद्धैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिवचं यादकान्भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृद्धिं ध्रुवं तेद्य कुर्वन्त्यमहीपृताम् असम्यक्व्यवचीलस्ते कुर्वद्भिस्तततं जयं सञ्चितसोऽधिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिव तत्र विभ्राश्रमभ्यासे वैश्यमेकं तदर्शसः स पृष्टस्तेन कस्त्वं भो हेतुच्चागमनेत्रकः स शोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपते प्रणयोदितं प्रत्युवाच स तं वैश्यप्रश्रयावनतो नृपम्. वैश्य उवाच. समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रधारैर्निरस्तच्च धनलोपादसाधुभिः विहीनच्च धनैर्धारैर्पुत्रैर्राधाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च धाराणां चात्र संस्थितः किन्नु तेषां गृहक्षेमम् अक्षेमं किन्नु साम्प्रतं कथं ते किन्नु सद्वृत्ता दुर्वृत्ता किन्नु मे सुधाः. राजोवाच. यैर्निरस्तो भवान् लुप्तैः पुत्रधारादिभिर्धनैः तेषु किं भवतः स्नेहमनुपत्नानि मानसं. वैश्य उवाच. एवमेव त्यथा प्राह भवान् अस्मद्गतं वचः किं करोमि न पत्नानि मम निष्ठुरतां मनः यैः सन्ध्यज्य पितृस्नेहं धनलुप्तैर्निराकृतः पतिस्वजनहार्तञ्च हार्तिदेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यञ्च जायते करोमि किं यन्न मनस्देव प्रीतिषु निष्ठुरं. मार्कण्डेय उवाच.
ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु युतौ यदा न्यायं यथार्हं देन संवितम् उपविष्टौ कथा काचित् चक्रदुर्वैश्यपार्थिवौ राजोवाच भगवं स्वामहं प्रष्टुमिच्छामि एकं वदस्व तत् दुःखाय यन्मे मनसः स्वच्छित्ता यत्तदां विना मम त्वं गदराजस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतपुत्रैर्दारैर्भृत्यैस्तदोज्जितः स्वजनेन स संयक्तस्तेषु हार्ति तथाभ्यति एवमेव तदाहं च द्वावभ्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोगाज्ञानिनोरपि ममास्य च भवत्यैषा विवेकान्तस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयच्च महाभागयातिशैवं पृथक् पृथक् दिवान्दाः प्राणिनः केचित् रात्रावन्दास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिज्ञो मनुजाः सत्यं किन्तु ते न हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगभक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पदङ्गान् सावसञ्चुषु घनमोक्षादृतान् मोहाद् बीड्यमानानभिक्षुता मानुषा मनुषव्याघ्रः साभिलाषाः सुतान् प्रति लोपात् प्रत्युपकाराय नन्वेतान् किन्न पच्यसि तथापि ममतावर्त्रे मोहकर्त्रे निभातिताः महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेच्छैषा दया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा फलादाकृष्य मोहाय महामाया प्रयच्छति दया विसृज्यते विश्वं जगते तच्छराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् प्रवीतिगतमुत्पन्ना सा कर्मा स्याच्च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यतुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमितं गतं तथापि तत्समुद्बद्धिर्बहुता श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यथा उद्बन्नेति तथा लोके सान्निध्याभ्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्ये कार्णवीकृते आस्तीर्यक्षेम भजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ स नाभिकमले विष्णु स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ शोग्रौ प्रसूप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्ताय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये धृता मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवी त्वमत्स्यन्त्ये च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगदौस्ये जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा
त्वं श्रीस्त्वम् ईश्वरीत्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिस्त्वं क्षान्तिरेव च खड्गिनी शूलिनी घोरा गतिनी चक्रिणी तथा शङ्किनी शापिनी भानपुशुण्डी परिगायुधा सौम्या सौम्यधरा शेष सौम्येभ्यस्त्वतिसुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसत्त्वाखिलात्मके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा मया त्वया जगत्सृष्टा जगत्पादात्तियो जगत् सोऽपि निद्रावशं विनीत कस्त्वां स्तोतुमिहेश्वरः विष्णुशरीरग्रहणमहमीशानयेव च कारितास्ते यदोत्तस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्त्वं प्रभावैश्वैरुधारे देवि संस्तुता मोहयैधौ दुरादर्शा वसुरौ मधुकैटभौ प्रबोधञ्च जगत्स्वामी नीयतामश्युतो लघु बोधच्चक्रिया तामस्य हन्तुमेधौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेऽप्यस्तदो रसः निर्गम्य दर्शने तस्थौ ब्राह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तदा मुक्तो जनार्दनः एकार्णवे हि शयना ततः स ददृशे चदौ मधुकैटभौ दुरात्मानाम् अतिवीर्यपराक्रमौ क्रोधरक्तक्षणावत्तुं ब्रह्माण्डं जनितोर्यमौ समुद्दाय तदस्ताभ्यां युयुते भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणा विभुः धावप्यतिबलोन्मत्तौ महामाया विमोहितौ उत्तवन्तौ वरोस्मत्तौ व्रियतामिति केशवं श्रीभगवानुवाच भवेतामद्य मे दुष्टौ मम वद्यावुभावपि किमन्येन वरेणात्र एतावत्तीव्रतं मम ऋषिरुवाच वञ्जिताभ्यामिति तदा सर्वमोपामयं जगत् विलोक्यताभ्यां गतितो भगवान् कमलेक्षणः आवां न हि नयत्रार्वी सलिलेन परिप्लुता ऋषिरुवाच तदेत्युक्त्वा भगवता शङ्खचक्रगताभृता कृत्वा चक्रेण वैश्चिन्ने जगने शिरसि दयोः एवमेषा समुत्पन्ना ब्राह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ओं जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये प्रथमोऽध्यायः ओं ऐं साङ्कायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै ऐं बीजाधिष्ठात्रे महाकालिकायै महाहुतिं समर्पयामि नमः स्वाहा।